अस्माभिः कुर्वन्तु। सीताकल्याण महोत्सव आरम्भसमये पूर्वान् स्तम्भ स्थापनपूजा कर्तुं योग्यता सिद्धिम् अनुग्रहाण योग्यता सिद्धिरस्तु। शुक्लां वरदं विष्णुं शशि ना. शुक्लां वरदं विष्णुं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। அங்கே ஒரு பூஜை இருக்குல்ல உனக்கு, காலையில் அன்றைக்கே சொல்லிட்டேன். मम पार्थ समस्त श्री परमेश्वर विघ्नेश्वर पूजा मध्ये करिष्ये, आदौ विघ्नेश्वर पूजा मध्ये करिष्ये। अपोपस्पृश्य ॐ गणानां त्वा गणपतिं हवामहे कविं कवीनाम् उपमस्रस्तुं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्मोदवे सीदसदनम्। ॐ श्रीमहागणपतये नमः। अस्माकम् हरिद्राबिम्बं सुमुखं श्रीमहागणपतिं ध्यायामि, आवाहयामि, पादयोः पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, मधुपर्कं समर्पयामि, शुद्धोदकस्नानं समर्पयामि, स्नानानन्तरम् आचमनीयं समर्पयामि, वस्त्र उपवीत आभरणं समर्पयामि, परिमलगन्धां धारयामि, गन्धस्योपरि हरिद्राकुङ्कुमं समर्पयामि, अक्षतान् समर्पयामि, पुष्पमालां समर्पयामि। पुष्पैः पूजयामि। ॐ सुमुखाय नमः। அங்கே அதே சேர்த்து கட்டுங்க. सुमुखाय नमः, एकदन्ताय नमः, कपिलाय नमः, गजकर्णकाय नमः, लम्बोदराय नमः, विघ्नाय नमः, विघ्नराजाय नमः, नमः नमः, द्वैमातराय नमः, धूमकेतवे नमः, गणाध्यक्षाय नमः, बालचन्द्राय नमः, गजाननाय नमः, वक्रतुण्डाय नमः, गणाय नमः, हेरम्बाय नमः, स्कन्दपूर्वजाय नमः, महादेवाय परिमलपत्रपुष्पाणि समर्पयामि। பாப்பா கண்ணா. धूपमाघ्रापयामि। ஆ வாங்க. ॐ दशाङ्गं मङ्गलं धूपं सुगन्धं सुनागरं कपिलाकृतं धूपयमतीक्षितं धूपमाघ्रापयामि, दीपं दर्शयामि, धूपदीपानन्तरम् आचमनीयं समर्पयामि, नैवेद्यं प्रोक्ष्य। महानैवेद्यं समर्पयामि, पूजिपरमायुक्तं नागवलितरितं कर्पूरचूर्णसंयुक्तं कर्पूरताम्बूलं समर्पयामि। ॐ नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमः श्रेयस्करं भोदराय ग्रन्थाय विघ्नविनाशिने श्रीवरदमूर्तये नमो नमः। कर्पूरनीराञ्जनं दर्शयामि, अनन्तरमाचमनीयं समर्पयामि, रक्षां धारयामि। मन्त्रपुष्प स्वर्णपुष्पादि समस्तोपचारान् समर्पयामि। இது வந்து துணி துணி இது வருது, வருது. அதே நகைச்சு கொண்டு வரட்டுமா? ஒரு நிமிஷம். என்ன எனக்கு தெரியாது, இங்கே சுத்தாங்க. எப்படி கட்டணும் தெரியாது. போடும்போது அதில் கொஞ்சம் பேர் இப்போ இல்லை. चतुर्भुजं ध्याये सर्वविघ्नोपशान्तये। मम पार्थ भूः। मम पात समस्त दुर्दक्ष्यद्वारा श्री परमेश्वर प्रीत्यर्थं तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते दयाङ्घ्रिकं स्मरामि करिष्यमाणस्य कर्मणः आदौ निर्विघ्नेन पश्यमाभ्यर्थं शुभे पूर्णया ब्रह्मणः द्वितीयवरात्रि श्रीसमरः कृपे मन्वन्त्रे अष्टाविंशतितमे कलियुगे प्रथमे भादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणकाशी वर्तमान व्यावकारिके भगवति क्रोधीनमसंवत्सरे उत्तरायणे ग्रीष्मऋतौ मिथुनमासे शुक्लपक्षे त्रयोदश्यां सुहृदौ वासरः वासरस्तु त्रयोदश्यां सुहृदौ वासरः वासरस्तु सौम्यवासरयुक्तायां विशाखानक्षत्रे उपरि अनुराधनक्षत्रयुक्तायां शुभनक्षत्रशुभयोग शुभकर्ण एवं गुणसकलविशेषेण विशिष्टायाम् अस्यां त्रयोदश्यां शुभदेव मम नारायणप्रीत्यर्थम् अस्मिन् पूर्व परः सीताकल्याणमहोत्सव समये आरम्भ स्तम्भपूजामध्ये तदङ्गत्वेन सीता कल्याण कमिटि इत्यादीनां सह कुटुम्बानां कृत्तिकादि भरणीनक्षत्रपर्यन्तं सर्वेषां भक्तमहाजनानाम् आयुरारोग्य ऐश्वर्याणामभिवृद्धं सर्वारिषसिद्धिं सर्वाभिषसिद्धिं सीता लक्ष्मणं परिपूर्णकृपाकटाक्षसिद्ध्यर्थं सकलकार्यसिद्ध्यर्थं सद्गुरोः परिपूर्णकृपाकटाक्षसिद्ध्यर्थं पूर्वोक्तसङ्कल्पधारण स्तम्भपूजामध्ये करिष्ये। वडक्कु கொடுங்க. அந்த தட்டியும் அப்போ மாமியோட வாங்கி வடக்கு போடுங்க. அதை வடக்கு போடுங்க, வடக்கு போடுங்க. கையை தொட்டுங்க. ஓம் வக்ரதுண்ட மகாகாய சூரியகோடிசமப்பிரபா அவிघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। महागणपते नमः। இஷ்டதேவதாபியர்ம பிரதேதாபியர்ம கோடி பிரார்த்தனை பிரதட்சணம். அங்கே இருக்கு தனியாக. போடுங்க, நீங்கள் போடுங்க, மாமிக்கு போடுங்க. महागणपते नमः। यदासनं प्रतिष्ठापयामि। புனார்த்தே க்ஷேமாய புனராகமனாய ச. அப்படியே கண்ணை ஊற்றிக்கோங்க. மாமி கொடுங்க. இதை சரசு வைங்க. மாமி சரசு வைங்க. எல்லாம் சரசு வைங்க. இல்லை, படத்தை அப்படியே எடுத்து உங்களுக்கு வேணும். பச்சதை மட்டும் கீழே எடுத்து வச்சு. நான் எடுத்துக்கிறேன். கொஞ்சம் மட்டும் நான் எடுத்துக்கிறேன். பால் சொல்லு. பால் சொம்பு அப்புறம். அப்புறம் எடுத்துக்கலாம். கை தீர்த்தம் சொம்பு வேணும். அதையும் நமக்கு இருக்கு. சொம்பு வேணும். இருங்க இருங்க, கிழக்கு பார்த்து நிற்போம். சொம்பு தண்ணி. அப்புறமா வைக்கலாம். நீங்கள் வந்து நின்று எடுக்கிறேன். வாங்க. இந்த துண்டோட வாங்க வந்து அப்படியே எடுத்து ஹோட்டல் இருக்கு. Video video. சமர்ப்பயாமி, ஆவாகயாமி. மேலே கட்டிக்கோ. पादयोः पाद्यं समर्पयामि, अर्घ्यं समर्पयामि, आचमनीयं समर्पयामि, मधुपर्कं समर्पयामि, शुद्धोदक स्नापयामि। अनन्तरम् आचमनीयं समर्पयामि, वस्त्रम् उपवेदम् आभरणं समर्पयामि। चन्द्रं இங்கே இருக்கு. धारयामि। शिवप्रियं समर्पयामि, अक्षतान् समर्पयामि। கீழே கொஞ்சம் தாங்கி விடுங்க, தாங்கி. கரெக்டாக கீழே கொஞ்சம் அப்படி புரியுங்க. पुष्पमालां समर्पयामि, पुष्पैः अक्षतान् समर्पयामि, पुष्पमालां समर्पयामि, पुष्पैः पूजयामि। ॐ ॐ श्री गुरवे नमः। ॐ श्री परमगुरवे नमः। श्री परमेश्वरी गुरवे नमः। श्री परापर गुरवे नमः। ॐ श्री परित्याग गुरवे नमः। ॐ श्री परकल्प गुरवे नमः। श्री सद्गुरुपादुकाभ्यां नमः। ஓம் கேசவாய நம, ஓம் நாராயணாய நம, ஓம் மாதவாய நம, ஓம் கோவிந்தாய நம, ஓம் விஷ்ணவே நம, ஓம் மதுசூதனாய நம, ஓம் திரிவிக்ரமாய நம, ஓம் வாமனாய நம, ஓம் ஸ்ரீதராய நம, ரிஷிகேஷாய நம, ஓம் பத்மநாபாய நம, ஓம் தாமோதராய நம, ஓம் சங்கர்ஷணாய நம, ஓம் பிரத்யும்னாய நம, ஓம் நீலோகிதாய நம, ஓம் அதோக்ஷஜாய நம, ஓம் புண்டரீகாட்சாய நம, ஓம் ஸ்ரீ வரதாய நம, ஓம் ஸ்ரீ வாசுதேவாய நம, ஓம் ஸ்ரீகிருஷ்ணாய நம, ஓம் ஸ்ரீராமாய நம, ஓம் ராமபத்ராய நம, ஓம் ராமச்சந்திராய நம, ஓம் ஸ்ரீ ரகுநாதாய நம, ஓம் சீதாய நம, ஓம் பிராமிய நம, ஓம் மகேஸ்வரி நம, ஓம் கௌமாரிய நம, ஓம் வைஷ்ணவிய நம, ஓம் வாராகிய நம, ஓம் மகேந்திரி நம, சமுண்டாய நம, மகாலட்சுமி நம, நானாவித பரிமள புஷ்பாணி சமர்ப்பயாமி. स्तंभराजाय विद्महे महादेवाय नमः तन्नः स्तंभ प्रचोदयात्। ओम आदित्याय नमः, ओम सोमाय नमः, ओम मंगलाय नमः, ओम बुधाय नमः, ओम गुरवे नमः, ओम बृहस्पतये नमः, ओम शुक्राय नमः, ओम शनीश्वराय नमः, ओम राघवे नमः, ओम केतवे नमः। कृत्तिकादि आदित्याय सोमाय मंगलाय बुधाय च गुरुशुक्र शनिभ्यश्च राघवे केतवे नमः। आदित्याय नवग्रह देवताभ्यो नमः। कृत्तिकादि भरणी नक्षत्रपर्यन्तम् अष्टाविंशति नक्षत्र देवताभ्यो नमः। दीवार योगर्ण पञ्चाङ्ग देवताभ्यो नमः। नानाविध पुष्पाणि समर्पयामि। असाध्य साधक स्वामी असाध्य तमगिमद रामदूत कृपा सिन्धु मत्कार्यं साधय प्रभो। आञ्जनेयमतिपाटलाननं काञ्चनाक्रमणीय विग्रहं पारिजातधर्मोवाचनं भावयामि भवमानन्दनं। यत्र यत्र रघुनाथकीर्तनं तत्र तत्र गतं बाष्पवारि परिपूर्णलोचनं मारुतिमदराक्षं मारुतदर्शनेन्द्रियं मनोयोधमिज्ञं श्रीरामदूतं श्रद्धा नमामि। அது அவர்கிட்ட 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 ஓம் ஸ்ரீராம ஜெய ராம ஜெய ஜெய ராம, ஓம் ஸ்ரீராம ஜெய ராம ஜெய ஜெய ராம, ஓம் ஸ்ரீராம ஜெய ராம ஜெய ஜெய ராம। நானாவித பரிமள புஷ்பாணி சமர்ப்பயாமி। திரியம் रसाङ्गं गुणं सुगन्धं सुमनोगरम् अभिलाषं संयुक्तं धूपोऽयं प्रतिनिष्ठितां धूपमाघ्रापयामि। दीपं दर्शयामि। பஞ்சாயத்து பார்த்தீங்க। ஒரு நிமிஷம் ஒரு நிமிஷம் நேரடி ஆகலாம்। மணி 6:40. தீபம் தரிசயாமி। धूपदीपानन्तरम् आचमनीयं समर्पयामि। नैवेद्यं प्रोक्ष्य தேங்காய் இது மட்டும் வச்சுக்கலாம். அதை விட்டுருண்ணா. அதான் அதுக்கு தான் இன்னொரு தேங்காய் இருக்காங்க. சதீஷ் சதீஷ் தேங்காய் பக்கத்துல நிக்கணும். அது வாரமாக வச்சுருக்கோம். கதலி நாளிகேரகண்டத்வயம் கதலி பிரணயமృత மகாநேதம் சம்சாமி மத்திய மத்திய பூமி கற்பூரதாம்பூலம் சமர்ப்பயாமி। சமஸ்தோபச்சாரான் சமர்ப்பயாமி। கற்பூரம் இன்னொரு ஒரு கற்பூரம் இருங்க। ஓம் தத்விஷ்ணாத் பரமம் பதகம் சதா விஷ்யந்தி சூரியः திவீவ சக்ஷுராததம் தத்விப்ராசோ விபண்யமோध्याग्ருவாகும் சசமிந்ததே விஷ்ணோர் பரமம் பதம் பர்யாभ्यानन्तराय सर्वस्वमेधिरात्रौ सममगर्भवति सर्वस्याभ्यै सर्वस्य जिज्ञै सर्वमेव तेन आप्नोति सर्वं जयति। तत्र कर्पूरनीराञ्जनं दर्शयामि। अनन्तरम् आचमनीयं समर्पयामि। पुष्पैः पूजयामि। रक्ष रक्षां धारयामि। இந்தாங்கய்யா. வாங்க மௌலி சித்தப்பா பிடிங்க. அடிக்கல என்ன கீழே மந்திரபுஷ்ப அருள் வேணுங்களாண்ணா. புஷ்பவான் புஷ்பவான் பஸ்வான் பவதி சந்திரமாபாபாம் புஷ்பம் புஷ்பவான் புஷ்பவான் பஸ்வான் பவதி ஏவம் வேத வேதாயனவான் பவதி வேதம் புஷ்பம் சமர்ப்பயாமி। சொன்ன புஷ்பாதி சமஸ்த உபச்சாரான் சமர்ப்பயாமி। சமஸ்தோபச்சாரான் சமர்ப்பயாமி। प्रदक्षिणं कृत्वा यानि यानि च पापानि जन्मान्तरकृतानि च दानानि च यच्छन्ति प्रदक्षिणपदे पदे प्रकृष्टभावनाथाय प्रकृष्टफलसिद्धे प्रदक्षिणं करोमि च प्रसीद पुरुषोत्तम। अनेन परि प्रार्थना प्रदक्षिण नमस्कारान् समर्पयामि। அது அது மூணு கூட்டு உடனே. சரி, எங்கே நடக்கணுமா? இன்னொரு.